आपके विचारों ने भाषा के प्रति हमारी समझ को और गहरा कर दिया है और भी बढ़ गया है। संस्कारों और मेहनत का हमारे जीवन में कितना महत्व है। संस्कृत के श्लोकों में इनका सुंदर वर्णन मिलता है। अब भव्या हमें कुछ श्लोकों का उच्चारण करके बताएंगी कि कैसे मेहनत, संस्कार और बुजुर्गों का आदर हमें जीवन में उन्नति की ओर ले जाता है। सुप्रभातम्। उद्यमेन सिद्ध्यन्ति कार्याणि न मनोरथैः, न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगा। अर्थात परिश्रम करने से ही हर काम सिद्ध होता है, मन की इच्छाओं से नहीं। जैसे कि सोए हुए शेर के मुंह में हिरण आदि जानवर अपने आप ही चले नहीं जाते। जंगल का राजा होते हुए भी शेर को अपने शिकार के लिए प्रेरित करना पड़ता है। अभिवादनशीलस्य नित्यं वृद्धोपसेविना चत्वारि तस्य वर्धन्ते आयुर्विद्या यशोबलम्। अर्थात नमस्कार करने वाला नित्य प्रति बूढ़ों की सेवा करने वाले के आयु, विद्या, यश और बल ये चारों बढ़ते हैं। अतः हमें विनम्रता से बड़ों की सेवा करनी चाहिए। धन्यवाद। आपका दिन मंगलमय हो। धन्यवाद भव्या। आपके श्लोक उच्चारण ने हमें न केवल संस्कृत के महत्व का एहसास कराया, बल्कि जीवन के मूल्य की भी याद दिलाई। संस्कृत भाषा न केवल एक प्राचीन धरोहर है, बल्कि यह हमारी संस्कृति की जड़ है, जिसमें विज्ञान, कला और साहित्य का अनमोल खजाना समाहित है। इस दिवस पर हमें गर्व है कि हम उस भाषा का सम्मान करते रहे जिसने हमारे जीवन को सदियों से मार्गदर्शित किया है। अब मैं आरोही को आमंत्रित करना चाहूँगी, जो हमारे सामने संस्कृत दिवस के महत्व पर अपने विचार प्रस्तुत करेंगे। आइए तालियों की गड़गड़ाहट से आपका स्वागत करें। सर्वेभ्यो नमः। सर्वेभ्यो नमः। मम नाम आरोही अस्ति। अहं पञ्चम कक्षायां पठामि। आदौ अहम् अस्माकं पवित्रायाः संस्कृतभाषायाः वर्णयितुम् इच्छामि। संस्कृतभाषा भारते प्राचीनतमासु भाषासु एका अस्ति, या अस्माकं संस्कृते वेदः, उपनिषदः, रामायणः, महाभारतम् इत्यादयः ग्रन्थाः संस्कृते एव लिखिताः सन्ति। अद्य अस्माकं कर्तव्यम् अस्ति यत् संस्कृतस्य प्रचारं प्रसारं च सर्वत्र करणीयम्। बालिकाः संस्कृतं पठेयुः। नवीनः विज्ञान प्रौद्योगिकी अनुसन्धानाय संस्कृतम् उपयोगं कुर्वन्तु। अस्माकं सर्वेषां प्रयासे एषा भाषा पुनः सजीवा भविष्यति। धन्यवादः। संस्कृतं धारयन्तु, संस्कृतं रक्षन्तु, संस्कृतं च सर्वत्र प्रचारयन्तु। जयतु संस्कृतं, जयतु भारतम्। धन्यवाद आरोही। इस अद्भुत और ज्ञानवर्धक वक्तव्य के लिए आपने हमें संस्कृत भाषा की महानता और उसकी समृद्ध विरासत के बारे में गहन विचार प्रदान किए। संस्कृत दिवस मनाने का मुख्य उद्देश्य यही है कि हम इस भाषा के प्रति अपनी निष्ठा और सम्मान को बनाए रखें और आने वाली पीढ़ियों को भी इसकी महत्ता से परिचित कराएं। हम सभी को इस भाषा की धरोहर को संरक्षित करने और इसे बढ़ावा देने का संकल्प लेना चाहिए। एक बार फिर से आरोही का धन्यवाद और अब आगे के कार्यक्रम की ओर बढ़ते हैं। अब मैं आमंत्रित करना चाहूंगी अन्वी को, जो एक सुंदर गीत प्रस्तुत करेगी। यह गीत संस्कृत भाषा और उसके सांस्कृतिक महत्व को उजागर करेगा। सुप्रभातम्। अहं नमामि मातरं, गुरुं नमामि सादरं, स्वयं पठामि सर्वदा, प्रियं वदामि सर्वदा, हितं करोमि सर्वदा, शुभं करोमि सर्वदा, विभुं नमामि सादरं, गुरुं नमामि सादरम्। चलामि नीतिसत्पथे, हरामि मातृभूव्यतां, दधामि साधुताव्रतं, सृजामि कीर्तिसत्कथाम्। प्रभुं नमामि सादरम्, अहं नमामि मातरम्, अहं नमामि मातरं, गुरुं नमामि सादरम्। धन्यवाद। धन्यवाद तन्वी। आपके गीत ने संस्कृत के सांस्कृतिक महत्व को एक नई दृष्टि से प्रस्तुत किया। अब सात्विक हमें संस्कृत की धरोहर और हमारी जिम्मेदारी के विषय पर अपने विचारों से अवगत कराएंगी। संस्कृत हमारी संस्कृति का अभिन्न अंग है और इसे सुरक्षित करना हमारा कर्तव्य है। आपके विचार हमें इस दिशा में प्रेरित करेंगे। सुप्रभातम माँ। ओम गजाननं भूतगणादिसेवितं कपीथजम्बूफलचारुभक्षणम् उमासुतं उपरि किञ्चित् वक्तुम् इच्छामि। आशासे भवन्तः ध्यानेन श्रोष्यन्ति एतत् मम विश्वासः। संस्कृतभाषा देवभाषा अस्ति। इयं भाषा सर्वेषां भाषाणां जननी अस्ति। इयं भाषायां वेदा, पुराणा, नीतिशास्त्र, चिकित्साशास्त्रम् अपि उल्लिखितम् अस्ति। इयं भाषा अस्माकं देशस्य प्राचीनतम भाषा अस्ति। वैज्ञानिकाः वदन्ति अस्यां भाषायां शब्दभण्डारः बहु विशालमस्ति। सङ्गणकस्य कृते अपि इयं भाषा समृद्धं तथा च सर्वोत्तमा भाषा अस्ति। अतः अहं प्रेरयामि भवन्तः। हर्षस्य विषयम् एतत् अस्ति, अस्मिन् सप्ताहे सम्पूर्णभारते संस्कृतसप्ताह उत्सवः प्रचलति। सर्वेभ्यः नमो नमः। धन्यवादः। धन्यवाद सात्विक। आपके शब्दों ने हमें हमारी जिम्मेदारी का एहसास कराया और संस्कृत के प्रति हमारे समर्पण को और दृढ़ किया। अब मैं नम्रता को एक मामले कविता प्रस्तुत करेगी जो हमारे देश के वीर सैनिकों को समर्पित है। यह कविता उन वीर जवानों की कहानी है जो हमारे देश की सीमाओं पर अपने प्राणों की आहुति देते हैं। सुप्रभातम्। एहि एहि वीर रे वीरतां विधेहि रे, भारतस्य रक्षणाय जीवनं प्रदेहि रे। त्वं हि मार्गदर्शकः, त्वं हि देशरक्षकः, त्वं हि शत्रुनाशकः, कालनागतक्षकः। साहसी सदा भवेह, वीरतां सदा भजेह, भारतीय संस्कृतिं मानसे सदा धरेः। पदं पदं मिलच्चलेत्, सोत्साहं मनो भवेत्, भारतस्य गौरवाय सर्वदा जयो भवेत्। एहि एहि वीर रे वीरतां विधेहि रे, भारतस्य गौरव संरक्षणाय जीवनं प्रदेहि रे। धन्यवादः। धन्यवाद नम्रता। आपकी कविता ने हमारे हृदय में वीर सैनिकों के प्रति गर्व और सम्मान की भावना जगा दी। मेरा करेंगे। संस्कृत का हमारे जीवन में और समाज में क्यों महत्व है, इस पर उनके विचार सुनते हैं। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। परम आदरणीय अस्माकं विद्यालयस्य संयोजिका महोदया, गुरुवर्यः, ज्येष्ठसहपाठिनः च, अद्य अहं दिवान् शर्मा भवतां समक्षे किञ्चित् वक्तुं पारे। विषयम् अस्ति संस्कृतभाषायां महत्त्वम्। सम्पूर्वात् क्रीधातुर्निष्पन्नः शब्दः संस्कृतशब्दः। संस्कृतभाषा विश्वस्य अखिलभाषासु प्राचीना भाषा वर्तते। विश्वस्य संस्कृतभाषातः जगद्भाषा प्रादुर्भवत् इति सर्वेषां भाषातत्त्वविदां मतम्। विश्वस्य प्राचीनं पुस्तकं ऋग्वेदः संस्कृतभाषायां लिखितः। संस्कृतभाषायां वेदः, उपवेदः, ब्राह्मणग्रन्थः, आरण्यकः, उपनिषदः, रामायणं, महाभारतम् इत्यादि अनेके आदर्शग्रन्थं लिखितः। विश्वस्य बन्धुत्वभावना अत्र दृश्यते। अयं निज परोवेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। सारत् वयं कथयितुं शक्यते एतद्देशः प्रसूतस्य सकाशात् पृथिव्या सर्वमानवः। धन्यवाद। जयतु संस्कृतं, जयतु भारतम्। धन्यवाद दिव्यांश, आपके विचारों ने संस्कृत भाषा के प्रति हमारी श्रद्धा को और भी दृढ़ किया। अब पांचवी कक्षा के मानविक संस्कृत के महत्व को गीत के रूप में प्रस्तुत करेंगे। कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतं, ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं। सरला भाषा मधुरा भाषा दिव्य भाषा संस्कृतं, सरला भाषा मधुरा भाषा दिव्य भाषा संस्कृतं, मुनिजनवाणी कविजनवाणी प्रियजनवाणी संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, वसतो वसतो रामचरितं प्रियजनभाषा संस्कृतं, वसतो वसतो रामचरितं प्रियजनभाषा संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, स्थाने स्थाने भारतदेशे सदने सदने संस्कृतं, कालिदासो जने जने कंठे कंठे संस्कृतं, मुनिजनवाञ्छा कविजनवाञ्छा प्रियजनवाञ्छा संस्कृतं, कविजनवाञ्छा प्रियजनवाञ्छा मुनिजनवाञ्छा संस्कृतं। धन्यवाद।